पश्यन्तात्मानमस्थितौ शक्नो प्राकृतात्मानो न पश्यन्ति चेतसः गदादित्वं गतं तेजो जगद्भासयतेऽखिलो गच्छन्नामसि यच्चाग्नो तत्तेजो विद्धि मामगौ कामाविश्वच भूतानि धारयामहमोजसा उष्णामीचौषधी सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधौ सर्वश्च चाहं हृदि सन्निविष्टो मतस्पति ज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृद्वेद विवेद चाहो द्वावैवो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कुतस्थोऽक्षर उच्यते उत्तमा